वारः अस्माकं विचारविषयाः वर्तन्ते। तत्र आद्यत्रयं जन्म मरणं पुनर्जन्म इत्येतत्त्रयं जीवसम्बन्धी वर्तते। अवतारश्च ईश्वरसम्बन्धी। अत्र आदौ अवतारविषये किञ्चित् निरूपयितुं शक्यते वा इति यत्नं करोमि। यतोहि अयं देशः भगवतो रामचन्द्रस्य श्रीरामचन्द्रस्य अवतारभूमिः इति। अवतारविषये सामान्यतः किमपि न निरूपितम् इत्येव सर्वैः उच्यते। सत्यं न निरूपितमेव। एतावता अवतारः इत्यत्र कोऽपि विरोधः भाष्यकारस्य अथवा संप्रदाये नास्ति। विरोधो वर्तते च न। अवतारकथाः इति वा अवतारनिरूपणम् इति वा यत् पुराणेषु वा इदानीन्तनलोके प्रसिद्धमप्यस्ति, तत्र वेदान्तशास्त्रस्य कश्चन विरोधो वर्तते इति तु नास्ति इति तु अस्माभिः वक्तुं शक्यते। कः नाम अवतारः इति उच्यते इत्युक्ते भगवानेव मायोपहितचैतन्यम् इति वेदान्तभाषया यः उच्यते, भगवान् स्वयमेव किञ्चित् शरीरम् आदाय संसारिणां स्वभावम् अनुसृत्य इव यथा लोके संसरति तत्स्वरूपम् अवतार इति प्रायेण व्यवह्रियते। तत्र यद्यपि अधिकरणे कुत्रापि अवतारविषये चर्चा तु नास्ति। पूर्वं हरिब्रह्मेन्द्रानन्दस्वामिपादैः इदमेकं दर्शितमासीत्। यावदधिकारम् अवस्थितिराधिकारिकाणाम् इत्यस्मिन् अधिकरणे केषाञ्चित् तत्त्वविदामपि तत्त्वज्ञानप्राप्त्यनन्तरमपि शरीरग्रहणम् इति दृश्यते। स च अवतारशब्देन कथयितुं शक्यते इति। तत्र किञ्चित् यद्यपि मार्गे आगतं, यद्यपि तत्र भगवतवतारः इति वक्तुं न शक्यते, तथापि अवतारस्य सूचनं तु तद् भवितुमर्हति। यतोहि अवतारो नाम कीदृशः, स्वस्य कर्मफल उपभोगाय शरीरं न गृह्णाति। भगवान् यद्यपि शरीरं गृह्णाति तथापि स्वकीयकर्मफल उपभोगाय शरीरं न गृह्णाति इति कृत्वा अयमपि अपान्तरनामा ऋषिः तत्त्ववित् भूत्वा यदि पुनः शरीरं गृह्णीयात् अवश्यं तत्तु स्वकीयकर्मफलभोगाय शरीरं न गृह्णाति इति तु स्पष्टं। तस्मात् तस्मिन् अंशे सादृश्यमात्रेण तदुदाहर्तुं शक्यते। तदपेक्षया इदम् अस्माभिः प्रमाणत्वेन ग्रहीतुं शक्यं। भाष्यवाक्यं भाष्यकाराणां तात्पर्यं तत्र अस्ति इत्यत्र अवतारविषये यत्तूक्तं हिरण्यश्मश्रुवादिरूपश्रवणं परमेश्वरे नोपपद्यते इति अत्र ब्रूमः। स्यात् परमेश्वरस्यापि इच्छावशात् मायामयं रूपं साधकानुग्रहार्थम् इति तु भाष्यम्। इदं तु भाष्यम् आरम्भभागे वर्तते प्रसिद्धम्। स्यात् परमेश्वरस्यापि इच्छावशात् मायामयं रूपं साधकानुग्रहार्थम् इति वर्तते। इयं पङ्क्तिः अस्माकं कार्यं साधयिष्यति। एतावता भगवान् किञ्चित् रूपं स्वीकृत्य आगच्छति, तद् रूपं शरीरम् इत्येव वक्तुं शक्यं वा इति चिन्तनीयं। यतोहि शरीरस्य लक्षणं शास्त्रेषु उच्यते भोगायतनं शरीरम् इति। इदं च भगवतः यत् शरीरं श्रीरामचन्द्रादेः शरीरं यत् प्रसिद्धमस्ति, तत्र स्वकीयो भोगः इति तु निरूपयितुं न शक्यते। तर्हि कर्माधीनत्वं भगवतः आपद्येत। तस्मात् कस्यचिदपि प्राणिनः तत् भोग आयतनं तु नास्ति, भोग्यं तु भवति। अन्ये तु ये जीवाः तं भजन्ते वा आस्वादयन्ति वा, तेषां भोगस्य विषयस्तु भवति, न तु स्वयं भोगायतनम् इति कृत्वा शरीरलक्षणं तत्र पूर्णं तु न योजयितुं शक्यते। तथापि शरीरवत् शरीरम् इति। परन्तु इदमपि एकम् आलोचनीयम्। एतावता यत् शरीरं तत् कर्मजन्यम् इति तु
नियमः त्यक्तव्यो भवति वा इति। स तु नियमः न त्यक्तव्यः। यतोहि पूर्वोक्तरीत्या भोगायतनरूपं यत् शरीरमस्ति तत्सर्वं कर्मजन्यमेव, अस्माकं शरीरं कर्मजन्यमेव। भगवतो यत् मायामयं शरीरम् आगच्छति इति दृश्यते तदपि कर्मजन्यमेव, परन्तु भगवतः कर्मजन्यं न, प्राणिनां कर्मजन्यं। येषां साधकानाम् अनुग्रहाय तत्स्वरूपं भगवता सृष्टं, तच्च पाञ्चभौतिकमेव सृष्टं, तच्च प्राणिनां कर्मजन्यम् इति स्वीकर्तव्यम्। एवञ्च कर्मणाम् इत्युक्ते यत्किञ्चित् लोके निष्पद्यते तत्सर्वं कस्यचित् प्राणिनः, केषाञ्चित् वा प्राणिनां कर्मणो निष्पद्यते, कर्मणः फलत्वेन निष्पद्यते इति अयं नियमः सर्वथा अव्यभिचरितो वर्तते। अत एव ईश्वरस्य मायामयं रूपम् अस्तु वा मास्तु वा तद्विषये निरूपणस्य विशिष्य प्रयोजनं नास्ति। यतोहि सर्वमपि जगत् प्राणिनां भोगार्थमेव, भगवता प्राणिनाम् अनुग्रहार्थमेव सृष्टं वर्तते इति कृत्वा इदमप्येकं स्वरूपं भगवदीयत्वेन व्यवहर्तुं शक्यम्। ईश्वरीयत्वेन व्यवहर्तुं योग्यं किञ्चित् स्वरूपं भगवता सृज्यते चेत् तदपि प्राणिनाम् अनुग्रहार्थं प्राणिनां कर्मफलं स्वीकृत्यैव सृज्यते इति कृत्वा अन्यत्र अन्यविषयेषु भौतिकेषु या सृष्टिर्निरूप्यते तदपेक्षया इदं तु अतिरिक्तं न भवत्येव। तस्मात् तत्र विशिष्य निरूपणं नापेक्षते इति कृत्वा अयं विचारः विशिष्य न कृतः इत्येव। एतावता तादृशं किञ्चित् न भवति इति तु न वक्तव्यमस्ति। अतः एतावनेव अवतारविषये निरूपणीयमस्ति इति अग्रे गच्छामि। रामकृष्णादि अवताराणां नटवद्व्यवहारः इत्येव प्रामाणिकैः ग्रन्थेषु निर्दिश्यते। जन्मविषये इतः परं विचारणीयं। जन्मविषये अनेके अंशाः गुरुचरणैरेव उक्ताः। इदानीम् अवशिष्टान् कांश्चन अंशान् अधिकरणक्रमेण एतद्विषये यदि अधिकरणद्वारा निरूपणं कर्तव्यं तत्र कानि अधिकरणानि विचारणीयानि इति किञ्चित् निर्दिश्य अग्रे गच्छामि। इदं तु एकम् अवधेयं। भगवता बादरायणेन ब्रह्मसूत्राणि किमर्थं रचितानि इत्युक्ते प्रसिद्धानां वेदान्तप्रमेयानां क्रमेण प्रतिपादनाय ब्रह्मसूत्राणि विरचितानि इति तु न, किन्तु प्रमेयं सर्वं श्रुतिवाक्यादेव सिद्धं च तत् प्रमेयं तेन प्रमाणभूतेन श्रुतिवाक्येन बोध्यते समर्प्यते न वा इति शङ्कायां तन्निर्णयाय युक्तिचिन्तनाय विशिष्य वाक्यतात्पर्यन्याय निरूपणाय इमानि सूत्राणि न्यायसूत्राणि विरचितानि वर्तन्ते। तस्मात् तत्र इदमित्थमिति एवं केवलं निर्दिश्य अग्रे गमनम् इति न भवति। एकैकोपि विचाररूपेण पूर्वपक्षसिद्धान्तक्रमेण आगच्छति। स सर्वोपि विचारः अस्माभिः इदानीम् अल्पेन समयेन न कर्तुं शक्यते इति कृत्वा इदानीं तु तत्र किम् अस्ति इति केवलं दृष्ट्वा उक्त्वा अग्रे विषयं प्रस्तौमि। उत्पत्तिः, जननं नाम उत्पत्तिः इत्येव। जनि प्रादुर्भावे इति धातुः। तर्हि आत्मनः उत्पत्तिविनाशौ जीवस्य उत्पत्तिरस्ति इति आयाति। जीवस्य जन्म अस्ति इत्युक्ते तत्तु न वक्तुं शक्यते इति आचार्यैः पूर्वमेव उक्तं। वेदान्तशास्त्रेण नाङ्गीक्रियते इत्येतावन्मात्रं न, लोकेपि युक्तिविरोधो भवति। भोक्तुः उत्पत्तिर्नाङ्गीकर्तव्या इत्येव। भोक्तुः उत्पत्तिर्यदि अङ्गीक्रियते तर्हि अनेके दोषाः भवन्ति इत्येवं दोषाणाम् अनेकेषां निरूपणम् अत्र कृतमस्ति, येन अस्माभिः तर्केणापि सः विषयः सम्यक् अवगन्तुं शक्यते। केवलम् उपदेशमात्रेण अवगन्तव्यः अयं विषयः इति न, तर्केण सम्यक् निरूपयितुं शक्यते। तत्र सूत्रभाष्ये द्वितीयाध्याये बौद्धमतखण्डनावसरे क्षणिकत्वाच्च इति सूत्रं। तेन सूत्रेण आत्मनः क्षणिकत्वं, क्षणिकविज्ञानम् आत्मा इति ये बौद्धाः वदन्ति तेषां मतं निराकृत्य निराकरणप्रसङ्गे अनेके युक्तयः निरूपिताः वर्तन्ते। आत्मनः क्षणिकत्वं, विनाशित्वम्, उत्पत्तिमत्वं च स्वीक्रियते चेत् के दोषाः भवन्ति इत्युक्तम्। अग्रेपि तत्रैव अग्रे उत्पत्त्यसम्भवादित्यधिकरणं। तत्रापि पाञ्चरात्रमतानुयायिनां मतं दूषितं। ते भगवतः सकाशात् जीवस्य उत्पत्तिं वदन्ति इति। इयञ्च यदि मुख्या उत्पत्तिर्विवक्षिता स्यात् तर्हि अयुक्त एव अयं सिद्धान्तः इति उत्पत्त्यसम्भवात् इति स्पष्टमेव सूत्रम्। आत्मविषये जीवात्मनः उत्पत्तिर्नाङ्गीकर्तव्या इति उक्तम्। इत्युक्ते अस्माकं
विषयप्रकाशकः यः कश्चन पदार्थः अयं पुरतो विद्यमानः प्रपञ्चः अस्माभिर्दृश्यते तत् येन पदार्थेन दृग्रूपेण अयं सर्वोपि अस्माभिः दृश्यते अवगम्यते प्रतीयते सः पदार्थः तस्य किमपि नामकरणं क्रियताम् आत्मा इति वा मन इति वा यत्किञ्चित् भवतु सः पदार्थः अस्माकं कृते विषयप्रकाशको यः पदार्थः तस्य उत्पत्तिः विनाशश्च नैव अङ्गीकर्तव्यः इति सम्यक् युक्त्या निरूपयितुं शक्यते। अनेकाः युक्तयः सन्ति। स्मृत्यनुपपत्तिः स्मृतिर्न उपपादयितुं शक्यते, प्रत्यभिज्ञानुपपत्तिः, जातमात्रस्य शिशोः वासनावशात् प्रवृत्त्यनुपपत्तिः, कृतहानापत्तिः, अकृत अभ्यागमापत्तिः, सत्कर्मणां वैयर्थ्यापत्तिः, सङ्घातपरार्थत्वनियमस्य भङ्गापत्तिः। बहु वक्तुं शक्यते मया, एतत् सर्वं निरूपणं विना बोधयितुं न शक्यं, तस्मात् तस्य अवकाशाभावात् त्यज्यते। एवं युक्तयः निरूपिताः। इतः परमपि आत्मनः उत्पत्तिर्नास्ति इति निरूपणाय अग्रे केषां केषाम् उत्पत्तिरस्ति इति विचाराय कश्चन पादः ब्रह्मसूत्रे आगतः वर्तते। तत्र पुनः अयं विचारः आनीतः। तत्र अधिकरणद्वयं चराचरव्यपाश्रयस्तु स्यात् तद्व्यपदेशो भाक्तः तद्भावभावित्वादिति एकं सूत्रं, न आत्मा अश्रुतेः नित्यत्वाच्च ताभ्यः इति अपरं सूत्रम्। एवम् अधिकरणद्वयम् आत्मनः उत्पत्तिर्नास्ति इत्येतन् निरूपणाय आगतमस्ति। यदि उत्पत्तिर्नास्ति तर्हि जायते म्रियते इत्यादि व्यवहारः किं कृतः किन्निमित्तः इत्येवं शङ्कायाः समाधानं च उक्त्वा इदम् उत्पत्त्यभावः इत्युक्ते जन्माभावः समर्थितः, वस्तुतः स्वरूपेण उत्पत्तिर्नास्ति इत्ययं विषयः समर्थितः। तर्हि किन्निमित्तः अयं जातो मृत इति व्यवहारः इत्युक्ते शरीरसम्बन्धनिमित्तः इति तु आचार्यैः पूर्वमेव उक्तं, बृहदारण्यकवाक्यञ्च उदाहृतम्। अत्रापि कानिचित् श्रुतिवाक्यानि आदाय चराचरव्यपाश्रयस्तु, चरं वा स्थिरं वा स्थावरं वा जङ्गमं वा वृक्षादिशरीरं स्थावरशरीरं, जङ्गमशरीरम् अस्मदादिशरीरम्, एवञ्च स्थावरं वा जङ्गमं वा शरीरं यदस्ति तत्सम्बन्धम् अभिप्रेत्य अयं जायते म्रियते इत्यादि व्यवहारः इति तु तत्र समर्थितं। न आत्मा अश्रुतेः नित्यत्वाच्च ताभ्यः इति अग्रिमम् अधिकरणं, तत्रापि आत्मनः उत्पत्तिर्नास्ति इत्येव समर्थितं। तर्हि उत्पत्तिर्नास्ति इति समर्थनाय अधिकरणद्वयं किमर्थम् इत्युक्ते इदमपि तत्र उक्तं। आद्येन अधिकरणेन मध्यकाले उत्पत्तिर्नास्ति, शरीर यत् इत्युक्ते लोके जायते म्रियते इत्यादि व्यवहारस्तु मध्यकाले अस्माभिः क्रियते, तावता जीवस्य उत्पत्तिः सिद्ध्यति वा इत्युक्ते न सिद्ध्यति। मध्यकाले उत्पत्तिर्नास्ति इत्येतत् घटपटादीनां यथा मध्यकाले संसारदशायाम् उत्पत्तिः, तथा आत्मनः उत्पत्तिर्न भवति इति निरूपणाय तदधिकरणम्। अग्रिमम् अधिकरणं तु कल्पादौ सृष्ट्यारम्भकाले आत्मनः आकाशस्सम्भूतः आकाशाद्वायुः इत्येवं मूलभूतानां यदा उत्पत्तिरुच्यते तस्मिन् काले आत्मनः सृष्टिः सम्भवति वा इत्येवं विचार्य तदपि न भवति इति निरूपणाय यदि तथा उच्येत तर्हि नित्यत्वादिभङ्गः स्यात्। अनेके हेतवः तत्र निरूपिताः। नित्यत्वम्, अजत्वम्, अविकारित्वम् एतत् सर्वं भग्नं स्यात्। जीवब्रह्म ऐक्यं तदपि भग्नं स्यात् इत्येवं जीवस्य उत्पत्त्यभावो निरूपितः। तस्मात् आत्मनः स्वरूपेण उत्पत्तिर्नास्ति, नाशश्च नास्ति। तर्हि जन्ममरणव्यवहारस्तु शरीरसम्बन्धनिमित्तः इति तु स्पष्टं जातम्। एतावता अद्वैतसिद्धान्ते परमार्थतः जीवस्य ब्रह्मणा सह शुद्धरूपेण ऐक्यं वक्तव्यम् इति तन्न स्यादिति भयात् जीवस्य उत्पत्तिर्नास्ति इति उच्यते इत्येतावन्मात्रं न। जीवब्रह्म ऐक्यम् अस्तु वा मास्तु वा सः अन्यो विषयः। भोक्तृत्वेन रूपेणापि भोक्ता इति यत् स्वरूपं जीवस्य वर्तते तेन रूपेणापि जीवस्य उत्पत्तिर्नास्ति इत्येव अभिप्रायः। शुद्धरूपेण अवश्यम् उत्पत्तिनाशादिकं निरूपयितुं न शक्यते इति तु स्पष्टम् अद्वैतिनां। परन्तु भोक्तेत्याहुर्मनीषिणः इति वर्तते खलु, आत्मेन्द्रियमनोयुक्तं भोक्तेत्याहुर्मनीषिणः। शरीर इन्द्रियादिकार्यकरणसम्बन्धविशिष्टं यत् स्वरूपमस्ति तस्य उत्पत्तिरस्ति वा इत्युक्ते तस्यापि उत्पत्तिर्नास्ति इत्येव। अतः शरीरस्यैव उत्पत्तिः मरणञ्च इति। एतावतापि शरीरस्यैव उत्पत्तिः मरणं, शरीरस्यैव जन्म, शरीरस्यैव मरणम् इति व्यवहारोपि अयुक्तः। वेदान्तशास्त्रे एवं व्यवहर्तुं शक्यते वा? वेदान्तशास्त्रे जन्म कस्य मरणं कस्य इत्युक्ते शरीरस्यैव जन्म,
शरीरस्यैव मरणम् इत्ययं व्यवहारः उचितो वा इत्युक्ते सोऽपि व्यवहारः न उचितः। यतः जन्ममरणादिकं तु आत्मन एव वक्तव्यं, भोक्तुरेव वक्तव्यं। जन्ममरणादिकं भोक्तुरेव वक्तव्यं, प्रारब्धनिमित्तं भोक्तुरेव प्रारब्धं सर्वं तस्यैव वक्तव्यं। परन्तु कथं वक्तव्यम्? आरोपितसम्बन्धेन शरीरसम्बन्धम् आदाय भोक्तुः जन्ममरणादिकम् इत्येव वक्तव्यम्। इयञ्च मुख्या उत्पत्तिर्न इत्यपि। इदं सर्वं शास्त्रीयो विषयः। कर्तृधिकरणन्यायेन अयं विषयः मया उक्तः, तत्तु विद्वांसः अवगन्तुं शक्नुवन्ति। अत्र जन्मशब्देन किं वक्तव्यम् इति किञ्चित् निरूप्यते। जन्मशब्देन पूर्व आचार्यैरुक्तरीत्या शरीरसम्बन्धो जन्म इत्येव वक्तव्यम्। अत एव मया उक्तं शरीरसम्बन्धो जन्म इति यदा उच्यते, अथवा स्थूलशरीरे सूक्ष्मशरीरप्रवेशो वा जन्म इति यदा उच्यते, इदानीं शरीरसम्बन्धः जन्म इति प्रथमं लक्षणं पश्यामश्चेत् शरीरसम्बन्धः कस्य? आत्मनः इति वक्तव्यं। सः वास्तविको मा भूत्, अविद्याकृतश्चेदपि शरीरसम्बन्धः आत्मन एव, तस्मात् आत्मन एव जन्म इति वक्तव्यं। यदि लक्षणं निरूपणीयं तर्हि किञ्चित् अत्र उच्यते मया। शरीरसम्बन्धः, शरीरसम्बन्धो नाम शरीरस्य आद्यः सम्बन्धः जन्म इति वक्तव्यं। यतः शरीरसम्बन्धः इदानीमपि अस्ति, तस्मात् शरीरस्य आद्यसम्बन्धो जन्म इति वक्तव्यं। परन्तु तथा यद्युच्यते तर्हि भगवतोपि अवतारः जन्म इत्युच्येत, तत्तु किञ्चित् व्यावर्तनं कर्तव्यम् इति यदि उच्यते तर्हि फलभोगाय जन्म, स्वकीयकर्मफलभोगाय शरीरस्य यज्जन्म, शरीरस्य यत् सम्बन्धः सः जन्म इति वक्तव्यं। तत्रापि किञ्चित् निरूपणीयमस्ति। स्वकीयकर्मफलभोगाय शरीरस्य सम्बन्धः स एव जन्म इत्युच्यते, अथवा शरीरे स्थूलशरीरे सूक्ष्मशरीरस्य सम्बन्धो जन्म इत्युच्यते, तर्हि कश्चित् अन्यो व्यवहारः वर्तते। योगी योगाभ्यासमहिम्ना कायव्यूहेषु प्रविशति इति अनेकानि शरीराणि सृष्ट्वा निर्माणकायम् इति शब्देन व्यवहारः। निर्माणकायम् अधिष्ठाय योगी योगान् भुङ्क्ते इति वर्तते। तर्हि निर्माणकायेषु सः अधितिष्ठति इति यत्र व्यवहारः, तत्र शरीरसम्बन्धस्तु जायते, परन्तु तत् जन्म इति शब्देन न व्यवह्रियते। तस्मात् किं कर्तव्यम्? इतोपि सम्प्रदायरीत्या कश्चित् परिष्कारः कर्तव्यः। स्वेच्छया नियन्त्रितः सम्बन्धो न यत्र तदेव जन्म। स्वेच्छया अनियन्त्रितः सम्बन्धः शरीरसम्बन्धः सः जन्म इति वक्तव्यं। योगी तु कथं करोति? स्वेच्छयैव शरीरान्तरे स्वकीयं सूक्ष्मशरीरं सङ्क्रामयति इति कृत्वा स तु तस्य यत् शरीरान्तरसङ्क्रमणं तत् जन्मशब्देन नोच्यते इति। अयं विषयः यावदधिकारम् आधिकारिकाणाम् इत्यस्मिन् अधिकरणे भाष्ये उक्तमस्ति। सकृत्प्रवृत्तमेव हि ते फलदानाय कर्माशयमतिवाहयन्तः। ते इत्युक्ते तत्र तत्त्वज्ञानिनः पुनः शरीरं प्राप्नुवन्तः ये भवन्ति, ते फलदानाय कर्माशयम् अतिवाहयन्तः स्वातन्त्र्येणैव गृहादिव गृहान्तरम् अन्यमन्यं देहं सञ्चरन्तः स्वाधिकारनिर्वर्तनाय अपरिमुषितस्मृतयः एव देहेन्द्रियप्रकृति वशित्वात् निर्माय देहान् युगपत् क्रमेण वा अधितिष्ठन्ति इति भाष्यम्। अत्र स्वातन्त्र्येण इति शब्दप्रयोगः कृतः। अस्माकं तु इदं शरीरम् अस्माकं स्वातन्त्र्येण नागतम्, अस्मदिच्छया नागतम्, अस्माकम् इच्छा तत्र अकिञ्चित्करी इति वर्तते। तस्मात् स्वेच्छया यदा शरीरान्तरं प्राप्नोति, भगवान् वा भवतु, योगी वा भवतु, तत्त्वज्ञानी वा भवतु, तत् जन्मशब्देन नोच्यते। एवञ्च शरीरसम्बन्धमात्रेण जन्म इत्यपि नास्ति, कश्चन परिष्कारः तत्र शास्त्रीयरीत्या अपेक्षते इति केवलं सूचितम्। अत्र भाष्ये इदमपि अस्ति। न चैते जातिस्मराः इत्युच्यन्ते त एव इते इति स्मृतिप्रसिद्धेः इति अग्रे। इत्युक्ते एते जातिस्मराः इति नोच्यन्ते। ये तावत् तत्त्वविदः शरीरान्तरं व्याप्नुवन्ति अन्तःकरणेन, ते जातिस्मराः इति नोच्यन्ते। यद्यपि सर्वं स्मरन्ति, परन्तु न जातिस्मराः। जातिस्मराः इति के उच्यन्ते? स्वकीयनियन्त्रणं विनैव शरीरान्तरं प्राप्तं पूर्वानुष्ठितकर्ममहिम्ना पूर्वजन्म ये स्मरन्ति ते जातिस्मराः। एते तु अन्ये एव न भवन्ति इति। इत्युक्ते अयं यः योगी शरीरान्तरं प्रविशति स एव अयम् इति त एव इते इति प्रत्यभिज्ञा वर्तते इति कृत्वा यदा शरीरान्तरं नूतनं स्वीक्रियते स एव एषः इति प्रत्यभिज्ञा न भवेत्, तदानीमेव शुद्धं जन्म इति उच्यते। अन्यथा जन्म इति व्यवहारो नास्ति इति
किञ्चित् व्यवहारः एतादृशः उपनिषत्सु वर्तते, शास्त्रे वर्तते इति सूचनायै इदमुक्तम्। इतः परं जन्मविचारं परित्यज्य मरणविचारे प्रविशामि। अत्र मध्ये लोकान्तरविचारः इत्युक्ते शरीरात् जीवस्य उत्क्रमणं मरणम् इति। यथा सूक्ष्मशरीरस्य स्थूलशरीरात् बहिर्गमनं मरणं, मरणानन्तरम् उत्क्रान्तिः गतिः आगतिः इति त्रयं वर्तते। तत्र गत्यागतिविषये लोकान्तरगमनविषये आचार्याः अग्रे निरूपयिष्यन्ति, अतः अवशिष्टम् अंशम् अहं निरूपयिष्यामि। तत्र लोकान्तरे शरीरसम्बन्धः लभ्यते चेदपि तज्जन्म इति शब्देन व्यवहर्तुं शक्यते, तत्र क्लेशो नास्ति। इहलोके वा लोकान्तरे वा यत् शरीरं लभ्यते तत् जन्म इत्यनेन व्यवहर्तुं शक्यते। लोकान्तरविषये बहुधा निरूपणमस्ति। लोकान्तरम् अस्ति न वा इत्यत्र न विवदितव्यं। यदि लोकान्तरं न स्यात् उत्कटस्य पुण्यस्य अत्युत्कटस्य च पापस्य उचितं फलम् अस्मिन् लोके प्रदातुं व्यवस्थैव नास्ति। अस्मिन् पार्थिवे शरीरे तादृशम् अत्युत्कटं सुखं वा अत्युत्कटं दुःखं वा दातुं व्यवस्थैव नास्ति इति तर्कः। इत्युक्ते अनया अनुपपत्या ज्ञायते तादृशं लोकान्तरं सम्भाव्यते इति। यद्यपि लोकान्तरविषये अस्माकं प्रत्यक्षं न भवति, अनुमानमस्ति वा इत्युक्ते एतादृशस्तर्को वर्तते। श्रुत्या वा स्मृत्या वा यत्किञ्चित् उपदिश्यते तत् लोके उपादेयं वर्तते, तर्हि अवश्यं स्वीकर्तव्यं। यदि लोकान्तरं न स्यात् अत्युत्कटस्य पुण्यस्य वा पापस्य वा भोगाय फलदानाय उचितं प्रदेशान्तरं तदुचितं च शरीरं यदि न स्यात् तर्हि इयं जगद्रचना एव अनुपपन्ना स्यात्। भगवता कृता इयं जगद्रचना असमा स्यात्। असमत्वमेव महदापद्येत इति कृत्वा असमत्वं वारयितुकामैरवश्यं इतः उत्कटं दुःखम् उत्कटं सुखं च अनुभवितुं योग्यं शरीरं लोकान्तरे जायते इत्यवश्यं स्वीकर्तव्यम्। अस्मिन् शरीरे अत्युत्कटं दुःखम् अस्माभिरनुभवितुमेव न शक्यम्। अत्यधिकं वेदना यदि जायते, पीडा जायते, वयं प्रज्ञाशून्या भविष्यामः, ततः परं दुःखं नास्ति। तर्हि किं कर्तव्यं? प्रज्ञावन्तं तं संस्थाप्य दुःखं भोजयितव्यं। तथाविधं शरीरं स्रष्टव्यं। तच्च इह लोके न सम्भवति इति कृत्वा अनेन तर्केण लोकान्तरम् ऊहितुं शक्यते। स्पष्टञ्च श्रुतिस्मृतिपुराणेषु प्रतिपादनमस्ति, तद्विषये आचार्याः वदिष्यन्ति। अत्र मरणविषये किं वक्तव्यं? प्रारब्धपरिसमाप्तौ मरणम् इत्येव। लिङ्गशरीरस्य स्थूलशरीरात् बहिर्गमनं मरणम् इति वक्तुं शक्यम्। अत्र काश्चन श्रुतयः निरूपिताः चतुर्थे अध्याये। अस्य सौम्यप्रयतः वाङ् मनसि सम्पद्यते, मनः प्राणे, प्राणस्तेजसि, तेजः परस्यां देवतायाम् इत्येवम् इदमेव एकं वाक्यं स्वीकृत्य कानिचित् अधिकरणानि प्रवृत्तानि वर्तन्ते। यः मुमूर्षुरस्ति, प्रारब्धं परिसमाप्यमानमस्ति, तस्य वाक् मनसि सम्पद्यते। वाक् मनसि सम्पद्यते इत्यस्य कः अर्थः इति निरूपितम्। इत्युक्ते वाग्मनसोः उपादानोपादेय भावो नास्ति, तस्मात् तत्र विलयस्तु न भवति। अतः वाचां प्रवृत्तिर्नास्ति, मनश्च कार्यकरं वर्तते इत्येकादशा वृत्तिलयः इति उच्यते। इदमेव वाङ् मनसि सम्पद्यते इत्यनेन उक्तम्। अनन्तरं मनः प्राणे इत्युक्ते मनसोपि वृत्तयः न जायन्ते, परन्तु शरीरे प्राणसञ्चारस्तु अस्ति, सा अग्रिमा दशा। अनन्तरं प्राणस्तेजसि, तेजः परस्यां देवतायाम् इति। अत्र प्राणस्तेजसि इत्यस्य कोऽर्थः इति श्रमेण विचारः कृतः। किमपि नास्ति, तत्र तेजसि इत्यनेन भूतसूक्ष्माणि ग्राह्याणि। तादृशभूतसूक्ष्मोपहिते शरीराध्यक्षे जीवे इत्यर्थः वक्तव्यः। प्राणः तेजसि इत्युक्ते भूतसूक्ष्मोपहिते जीवे इत्यर्थः। भूतसूक्ष्मम् इत्येकः शब्दः भाष्यकारैः प्रयुज्यते, वेदान्तशास्त्रेषु भवति। सूक्ष्मभूतं भूतसूक्ष्मम् इति शब्दद्वयं। तत्र सूक्ष्मभूतानि इति तानि उच्यन्ते यानि तत्र लोकान्तरे शरीरान्तरारम्भकाणि, न तु मूलपञ्चभूतानि। मूलभूतानि पञ्चभूतानि अपञ्चीकृतानि पञ्चभूतानि न, किन्तु लोकान्तरे शरीरान्तरारम्भकानि भूतानि अत्र भूतसूक्ष्माणि इति शब्देन उच्यन्ते। तदुपहिते जीवे विलयं प्राप्नुवन्ति। अनन्तरं तेजः परस्यां देवतायाम् उपहिते आत्मनि परमात्मनि विलयं प्राप्नुवन्ति इति। प्रायेण श्रुतौ एवं निर्देशः लब्धुं शक्यते।
सुषुप्तौ वा अन्यत्र वा यदा किमपि शरीरेन्द्रियादिकं कार्यकरणसङ्घातस्य व्यापारे एव नास्ति तर्हि अयं परमात्मनि विलीनः इति सुषुप्तौ अपि एतादृशं निरूपणमस्ति। इदञ्च अत्यन्तम् आत्यन्तिकविलयो न किन्तु उपहिते आत्मन्येव अयं विलयः इत्यपि भाष्यकारैः स्फुटं तत्र प्रदर्श्यते। इतः परम् आसृत्युपक्रमादित्येकम् अधिकरणम्। अस्मिन् अधिकरणे तत्र केषां सर्वेषाम् उपासकानाम् अनुपासकानां च सामान्यानां जीवानामपि एतादृशशरीरात् उत्क्रान्तिः मरणम् इति यदुच्यते तत्र अयमेव क्रमः वा इत्येवं विचारः कृतः। तत्र उक्तम् अयमेव क्रमः, शरीरात् निष्क्रान्तेः अयमेव क्रमः। परन्तु सृत्युपक्रमपर्यन्तम् आसृत्युपक्रमात् इतः परम् उपासकास्तु मार्गान्तरेण गच्छन्ति। देवयानः पन्था देवयानमार्गः इति कश्चन मार्गः वर्तते, तेन मार्गेण लोकान्तरं गच्छन्ति। तस्य मार्गस्य उपक्रमपर्यन्तम् अयमेव क्रमः द्रष्टव्यः इति तेन अधिकरणेन निर्णीतं। तदनन्तरम् एकं सूत्रं तदोकोग्रज्वलनं तत्प्रकाशितद्वारः विद्यासामर्थ्यात् तच्छेषगत्यनुस्मृतियोगाच्च हार्दानुगिधीतः शताधिकया इत्येकं सूत्रम्। अस्मिन् सूत्रे केचन विशेषाः निरूपिताः। केवलम् एकम् अंशद्वयम् उक्त्वा समापयामि। तत्र ओकोग्रज्वलनं तत्र तस्य उपसंहृतवागादिकलापस्य उच्चिक्रमिषतोः विज्ञानात्मनः उच्चिक्रमिषतः विज्ञानात्मनः ओकः आयतनं हृदयम्, ओकशब्देन हृदयम् उच्यते, तस्य अग्रस्य उज्ज्वलनं भवति इत्युक्तम्। अग्रोज्वलनम् इत्यनेन किम् उच्यते इति व्याख्याकारैः स्पष्टीकृतमस्ति। जन्मान्तरस्मरणं भवति, जन्मान्तरप्रतिभासो भवति, इदमेव हृदयस्य अग्रस्य उज्ज्वलनम् इति शब्देन उच्यते इत्युक्तम्। इदञ्च तृणजलूकान्यायम् अवलम्ब्य पूर्वमेव आचार्यैः स्पष्टीकृतः अस्ति। अत्र पूर्वस् इत्युक्ते प्राप्यमाणस्य स्वीकरिष्यमाणस्य शरीरस्य क्षणमात्रेण किञ्चित् अनुभवः तस्य भवति इति तत्र उक्तम्। अनन्तरम् अन्येपि अंशाः तत्र भवन्ति, तद् सर्वं न निरूपयितुं समयो नास्ति, अग्रे गच्छामि। अत्र तृणजलूकान्यायस्य सर्वांशेन समन्वयो न कर्तुं शक्यते। तृणजलूका सः कीटः तृणान्तरं गृहीत्वा अनन्तरमेव पूर्वं तृणं त्यजति, परन्तु अत्र गृहीत्वा इत्यस्य ज्ञात्वा इत्यर्थः स्वीकर्तव्यः, न तु ग्रहणं, शरीरान्तरग्रहणात् पूर्वमेव पूर्वशरीरं त्यजति इति दृश्यते। अनन्तरं विदुषः उत्क्रमणं नास्ति, न तस्य प्राणाः उत्क्रामन्ति इत्यत्र श्रुतिमादाय समर्थनं कृतम् अधिकरणान्तरे। यदि उत्क्रान्तिर्नास्ति तर्हि गत्यागति अपि न भवतः। एवञ्च यदि जन्मान्तरं स्वीकर्तुं प्रारब्धमस्ति तदानीमेव पुनर्जन्म भवति, अन्यथा न भवति इति। तर्हि पुनर्जन्मविषये एकम् अंशम् उक्त्वा विरमामि। कस्य पुनर्जन्म भवति इत्युक्ते एकेन वाक्येन उच्यते, यः ब्रह्मोपासनं कृत्वा ब्रह्मलोकं गतः तस्य पुनर्जन्म नास्ति। ब्रह्मसाक्षात्कारवतश्च पुनर्जन्म नास्ति, अन्यस्य सर्वस्यापि पुनर्जन्म भवति इत्येव। ब्रह्मोपासनं कृत्वा ब्रह्मलोकं गतः इति किमर्थं वक्तव्यम् इत्युक्ते ब्रह्मलोकगमनाय ब्रह्मोपासनमेव कर्तव्यमिति नास्ति, अन्यान्यपि कानिचित् उपासनानि ब्रह्मलोकं प्रापयन्ति इति वचनबलेन अस्माभिर्ज्ञातुं शक्यते। यथा पञ्चाग्निविद्यादीनि, तान्युपासनानि कृत्वापि कश्चित् ब्रह्मलोकं गन्तुमर्हति, परन्तु तावन्मात्रेण तत्र यदि तत्त्वज्ञानं न प्राप्तं तर्हि तस्य पुनर्जन्म भवत्येव। इमं मानवम् आवर्तं नावर्तन्ते इत्यत्र इमम् इति विशिष्य किम् अवधारणं कृत्वा भगवत्पादैः इदम् अत्र श्रुतेः तात्पर्यम् एवं वर्णितमस्ति। अत एव ब्रह्मलोकं गच्छति इत्येतदेव क्रममुक्तेर्का हेतुः इति न मन्तव्यम्। ब्रह्मभुवनान् लोकाः पुनरावर्तिनोऽर्जुन इति गीतावाक्यमपि अत एव सङ्गच्छते। एवञ्च कार्यात्यये सः अध्यक्षेण अतः परमभिधानात् इत्यत्र कार्याधिकरणे सूत्रेण न स पुनरावर्तते इत्यादि श्रुतिम् आलोच्य अयं निर्णयः। ये ब्रह्मोपासनं कृत्वा ब्रह्मलोकं गताः तेषां तत्र पुनरावृत्तिर्नास्ति इत्ययं विषयो निरूपितः। प्रतीकोपासकानां तु पुनरावृत्तिर्भवति इत्युक्ते ब्रह्मलोकगमनमेव नास्ति इत्यपि तत्र निरूपितम्। अत्र निर्गुणब्रह्मसाक्षात्कारवतः लोकान्तरगमनं नास्ति इति तु प्रतिषेधादिति चेन्न शारीरात् तानि परे तथा ह्याह कलाप्रलयाधिकरणम् इत्युच्यते। अविभागो वचनादित्याद्यधिकरणेषु तस्य समर्थनं कृतमस्ति। तस्य कश्चन अपवादश्च उक्तः। तद् अपवादं निरूपयितुमेव यावदधिकारम् अवस्थितिराधिकारिकाणाम् इत्यधिकरणम् आगतम्। इत्युक्ते ब्रह्मज्ञानं प्राप्तम् इत्येतावन्मात्रेण पुनर्जन्म न विद्यते इत्यपि नास्ति। कदाचित् प्रारब्धं यदि
अनेकजन्मप्रारकं प्रापकं प्रारब्धमस्ति तस्य, तर्हि तदनुसारेण पुनरपि तस्य जन्म भवति। आधिकारिकाः इत्युक्ते ये भगवता अधिकारविशेषे नियुक्ताः ते यदि ब्रह्मविदः भवन्ति, ब्रह्मविदामपि कदाचित् अधिकारविशेषे आधिकारिकेषु पदेषु नियुक्तिर्भवति, तर्हि तत्तेषां प्रारब्धमित्यवगन्तव्यं। यद्यपि स्वकीयकर्मफलभोगाय नास्ति, परन्तु ब्रह्मवित्वादेव, तथापि भगवन् इत्युक्ते प्रारब्धं तु अवशिष्यते इत्येव खलु, तर्हि कर्मफलभोगाय इत्यपि वक्तुं शक्यं। नाम एवम् अवगन्तव्यं, कस्यचित् अस्माकं कर्मणां फलं कदाचित् कस्यचित् एकस्य कर्मणः फलम् अनेकजन्मप्रदायकं भवति, न भवति इति वक्तुं न शक्यम्। एकं कल्पयामः, प्रापकम् एकं कर्म पुण्यं वा पापं वा केनचित् अनुष्ठितं, पञ्चमे जन्मनि तस्य ब्रह्मज्ञानं प्राप्तम्। इतः परं यद्यपि आवरणशक्तिर्नास्ति अविद्यायाः, विक्षेपस्तु अनुवर्तते, सर्वं वर्तते यद्यपि, तथापि प्रारब्धम् अवशिष्टम् इति कृत्वा यावत् तस्य तावदेव चिरम् इत्यादि श्रुत्युक्तरीत्या, चिरम् इत्युक्ते अनेकानि जन्मानि प्रापयितुं तानि तत् कर्म प्रभवति इति कृत्वा अवशिष्टं जन्मद्वयम् अस्ति एव इति कृत्वा पुनरपि जन्मद्वयं सम्भाव्यते। तस्मात् ब्रह्मसाक्षात्कारवतोपि प्रारब्धं जन्मान्तरदायकं प्रारब्धं प्रागेव फलदानाय उन्मुखीभूतमस्ति, तर्हि तद् जन्मान्तरं पुनः भवत्येव इति तस्य अपवादः तस्मिन् अधिकरणे निरूपितः। एवं विषकलिताः अनेके अंशाः निरूपिताः। यदि अवकाशः एतावत्पर्यन्तमेव इति विरम्यते। अधिकः समयः स्वीकृतश्चेत् क्षन्तव्यं। नमस्कारः।